ఓం నమ శివాయ. అర్ధనారీశ్వర అష్టోత్తర శతనామ స్తోత్రం. ఓం చాముండికాంబా శ్రీకంఠ పార్వతీ పరమేశ్వర మహారాజ్ఞీ మహాదేవ సదారాధ్యా సదాశివ శివార్ధాంగీ శివార్ధాంగో భైరవీ కాళభైరవ శక్తిత్రితయరూపాఢ్యా మూర్తిత్రితయరూపవాన్ కామకోటి సుపీఠస్థ కాశీ క్షేత్రసమాశ్రయ దాక్షాయని దక్షవైరీ శూలిని శూలధారక హ్రీంకార పంచరశుకి హరిశంకరరూపవాన్ శ్రీమద్ గణేశజననీ షడానన సుజన్మభూః పంచప్రేతాసనారూఢా పంచబ్రహ్మస్వరూపభృత్ చండముండశిరశ్చేత్రీ జలంధరశిరోహరः సింహవాహ వృషారూఢः శ్యామాభా స్ఫటికప్రభः महिषासुरसंहर्त्री गजासुरविमर्दनः महाबलाचलावासा महाकैलासवासभूः भद्रकाली वीरभद्रो मीनाक्षी सुन्दरेश्वरः बण्ढासुरादिसंहर्त्री दुष्टान्धकविमर्दनः मधुकैटभसंहर्त्री मधुरापुरनायकः कालत्रयस्वरूपाढ्या कार्यत्रयविधायकः गिरिजाता गिरीशश्च वैष्णवी विष्णुवल्लभः विशालाक्षी विश्वनाथः पुष्पास्त्र्या विष्णुमार्गणः कौस्तुभवसनोपेता व्याघ्रचर्माम्बरावृतः मूलप्रकृतिरूपाढ्या परब्रह्मस्वरूपवान् रुण्डमाला विभूषाढ्या लसद्रुद्राक्षमालिकः मनोरूपेक्षुकोदण्डा महामेरुधनुर्धरः चन्द्रचूडा चन्द्रमौलिः महामाया महेश्वरः महाकाली महाकालो दिव्यरूपा दिगंबरः बिन्दुपीठ सुखासीनां श्रीमद् ओंकारपीठगः हरिद्रा कुङ्कुमालिप्ता भस्मोद्धूलितविग्रहः महापद्माटवीलोला महाबिल्वाटवीप्रियः सुधामयी विषधरो मातंगी मुकुटेश्वरः वेदवेद्या वेदवाजी चक्रेशी विष्णुचक्रधः जगन्मयी जगद्रूपो मृडानी मृत्युनाशनः रामार्चितपदाम्बोजा कृष्णपुत्र वरप्रदः रमावाणी सुसंसेव्या विष्णुब्रह्म सुसेवितः सूर्यचन्द्राग्निनयना तेजस्त्रयविलोचनः चिदग्निकुण्डसम्भूता महालिङ्गसमुद्भवः कम्भुकण्ठीकालकण्ठो वज्रेश्री वज्रिपूजितः त्रिकण्टकी त्रिभङ्गीशः भस्मरक्षा स्मरान्तकः हयग्रीववरोद्धत्री मार्कण्डेयवरप्रदः चिन्तामणिगृहावासा मन्दाराचलमन्दिरः विन्ध्याचलकृतावासा विन्ध्यशैलार्यपूजितः मनोन्मनी लिङ्गरूपो जगदम्बा जगत्पिता योगनिद्रा योगगम्यो भवानी भवमूर्तिमान् श्रीचक्रात्मर रथारूढ़ा धरणीधर संस्थितः श्रीविद्या वेद्य महिमा निगमागम संशयः दशशीर्ष समायुक्ता पंचविंशतिशीर्षवान् अष्टादशभुजायुक्ता पंचाशत्करमण्डितः ब्राह्म्यादिमातृकारूपा शताष्टेकादशात्मवान्
स्थिरास्तानुस्तथा बाला सद्यो जात उमामृडः शिवा शिवश्च रुद्राणि रुद्रश्चैवेश्वरीश्वरः कदम्बकाननावासा दारुकारण्यलोलुपः नवाक्षरी मनुस्तुत्या पञ्चाक्षरमनुप्रियः नवावर्णसम्पूज्य पञ्चायतनपूजितः देहस्थषट्चक्रदेवी देहराकाशमध्यगः योगिनी गणसंसेव्या भृङ्ग्यादिप्रमथावृतः उग्रतारा घोररूपा शर्वाणि शर्वमूर्तिमान् नागवेणी नागभूषो मन्त्रिणी मन्त्रदेवतः ज्वलज्जिह्वा ज्वलन्नेत्रो दण्डनाथा दृगायुधः पार्थाञ्जनास्त्रसन्धत्री पार्थपाशुपतास्त्रधः पुष्पवच्चक्रताटङ्का फणिराजसुकुण्डलः बाणपुत्री वरोद्धत्री बाणासुरवरप्रदः व्यालकञ्चुकसंवीता व्यालयज्ञोपवीतवान् नवलावण्यरूपाढ्या नवयौवनविग्रहः नाट्यप्रिया नाट्यमूर्तिः त्रिसन्ध्या त्रिपुरान्तकः तन्त्रोपचारसुप्रीता तन्त्रादिमविधायकः नववल्लीष्टवरदा नववीरसुजन्मभूः भ्रमरज्या वासुकिज्यो भेरुण्डा भीमपूजितः निशुम्भशुम्भदमनी नीचापस्मारमर्दनः सहस्राराम्बुजारूढा सहस्रकमलार्चितः गङ्गासहोदरी गङ्गाधरो गौरी त्रयम्बकः श्रीशैलभ्रमराम्बाख्या मल्लिकार्जुनपूजितः भवतापप्रशमनी भवरोगविनाशकः चन्द्रमण्डलमध्यस्था मुनिमानसहंसकः प्रत्यङ्गिरा प्रसन्नात्मा कामेशी कामरूपवान् स्वयंप्रभा स्वप्रकाश कालरात्रि कृतान्तहृत् सदान्नपूर्णा भिक्षाटो वनदुर्गा वसुप्रदः सर्वचैतन्यरूपाढ्या सचिदानन्दविग्रहः सर्वमङ्गलरूपाढ्या सर्वकल्याणदायकः राजराजेश्वरी श्रीमद्राजराजप्रियङ्करः अर्धनारीश्वरस्येदं नाम्नाष्टोत्तरं शतं पठन्नर्चयन् सदा भक्त्या सर्वसाम्राज्यमाप्नुयात् श्रीस्कान्दमाहापुराणे अर्धनारीश्वर अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।